श्रीमिथिलाष्टकम्। यज्ञाय दिव्यं जनकेन हृष्टं सेवे निषेव्यं सुसुखेन सद्भिः विदेहजाकुण्डमगुण्डिताय जन्मस्थलं श्रीजनकात्मजायाः सुजानुनारिङ्गणमर्भभावे नृत्यं विहारः कलभाषणं च विराजते यत्र विदेहजायाः सेवे गृहं तज्जनकस्य राजः विहारकुण्डं जनकात्मजायाः स्नानस्थलं पक्षिविहारचित्रं सीतालतावेष्टितरामविनोदकुञ्जं मधुरं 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 भजेऽहम्। सभां विशालां जनकस्य राज्ञो यत्रैव रामो धनुषो विभेदं चकार सीताग्रहणोन्मुखः सन् अधिष्ठितां मारुतिना भजेताम्। यत्र प्रवृत्तो मधुरो विवाहः पाणिग्रहः सप्तपदी शिलाभूः श्रीरामभद्रेण विदेहजायाः प्रेम्णैव सेवे मणिमण्डपं तत् किशोरयो प्रेमविहारसंज्ञा शृङ्गारमाधुर्यरसाढ्यभावं विदेहजा राघवयोरनन्यम् अभिन्नयोर्दास्य सुखेन सेवे विहारिणो सत्मधनान्नदान विशिष्टकोशं जनकस्य चित्रं सेवे पवित्रं सुपरिक्रमादिं पुण्यं धनुर्धाम समीपसंस्थं वधूवरप्रेष्ठविरामसत्म रत्नौघनाम्ना प्रथितं मनोज्ञं सागेदमार्गस्थमनन्यभक्तिः सेव्यं भजे प्रेमनिधिप्रकर्षम्। सेव्यं भजे प्रेमनिधिप्रकर्षम्। रचितं रङ्गनाथेन मधुरं मिथिलाष्टकं प्रमोदं जनये नूनं रसिकानां रसात्मनोः। इति श्रीमिथिलाष्टकं सम्पूर्णम्।